विज्ञापनमवधानेन श्रूयताम् अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्रीज्वालोग्रगण्डभैरुण्ड योगानन्द लक्ष्मीनारसिंहस्वामिनः दिव्य परिपूर्णानुग्रहेण एतेषाम् भगवद्भक्तानाम् अखण्डायुरारोग्य सकलैश्वर्याभिवृद्ध्यर्थम् विश्वशान्त्यर्थम् लोककल्याणार्थम् सर्वसम्पत्समृद्ध्यर्थम् सङ्कल्पिता नवाह्निक एककुण्डात्मक वार्षिक ब्रह्मोत्सवाख्यकर्म कर्तुम् योग्यता सिद्धिरस्ति अनुगृह्णन्तु भवन्तः योग्यता सिद्धिरस्तु गृहीतः श्वासने उपविश्य मर्चो विहवेश्वस्तु भयम् द्वेन्धानास्तनुवम् भुषेमास्मै प्रजयामादनोभिर्मारधामद्विषते सोमराजन्ने निर्मण्यम् प्रतिनुदन् पुरस्ताददभ्यो गोपा परिपाहि नस्तोऽत्यञ्चोऽयन्तु निगुतः पुनस्ते महिषान् चित्तम् प्रबुधा विनेशते धातॄणाम् भुवनस्य यस्पतिर्देवगु सुवितारमधिनातिशाहो यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् यजानो महिषः शर्मयगोसदस्मिन् पुरुहोतः पुरुक्षो नः प्रजाये हर्यश्वमृडयेन्द्रमानो रीरिषो मापराधाः सपत्ना अपदे भवन्विन्द्राग्निभ्यामवबाधामहेतावरुद्रादित्या उपरिस्पृशम् नोग्रन्थेत्तारमधिराजमक्रन् वाञ्छमिन्द्रममुतो हवामहे योगोजिद्धनजिदस्वदिद्यः मन्नो यज्ञम् विहवेदुषस्वास्य कुर्मो हरिवो मेदिनम् त्वाम् देवीम् वाचमजनयन्त देवास्ताप्तिशिस्वरूपाः पशवो वदन्ति मानो मन्त्रेशमोर्जम् दुहानाधेनुर्वागस्मानुपसुष्टुतैतु अयम् मुहूर्तस्य मुहूर्तोऽस्तु भादीनाम् गुरुम् पूर्वमिन्दिरा गृहमेधिलो पाञ्चरात्र प्रवर्तारम् वन्दे नारायणम् प्रभुम् विश्वक्सेनम् दधातार्क्ष्यम् भरद्वाजम् कपिञ्जलम् वसिष्ठादिमुनीन् वन्दे पाञ्चरात्र प्रवर्तकाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजौ नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यद्विरदवक्त्राद्याः पारिषद्याः परश्वतौ निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव बलम् दैवबलम् तदेव लक्ष्मीपदे तेऽङ्घ्रियुगम् स्मरामि योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानेतर्मधर्मवा सकल कल्याण भाजनम् यत्र जायते समदम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलो येषाम् हृदिस्थो भगवान् मङ्गलाय तनो हरिः यस्तेषाम् जयस्तेषाम् कुतस्तेषाम् पराभवः येषामिन्द्रीवरस्यामोर्दयस्थो जनार्दनः धामपहर्तारौ दातारौ सर्वसम्पदा भोगाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्याम् नमः श्रीसीतारामाभ्याम् नमः श्रीमहालक्ष्मी गोदा समेतस्य श्री नृसिंह परब्रह्मणे नमः श्रीमदनन्दगरुड विश्वक्सेनादि भक्तपरिवारेभ्यो नमः द्वारपालकेभ्यो नमः श्रीकेशवादि चतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुशपरकालयामुनयतिवराधि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारम् कुर्यात् आचार्यः
दर्भेश्वासेनो दर्भान् धारयमानः पवित्रपाणिः प्राणानायम्या ॐ पृथिव्याः मेरो पृष्ठऋषिः श्रीकूर्मो देवता सुबलं छन्दः आसने विनियोगः अनन्तासनाय नमः सर्वस्य परब्रह्म ऋषिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ॐ शुभाभ्युदयार्थं च शुभे शोभने मङ्गले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णागोदावरयोर्मध्यदेशे शोभनदेवालये श्रीयादाद्रिक्षेत्रे आस्थानमण्डपे समस्तदेवता भगवद्भागवत आचार्य सन्निधौ अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमानव्यावहारिक चान्द्रमानेन श्रीप्रभवादिषष्ठिसंवत्सराणां मध्ये स्वस्ति श्री शोभकृत्नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे अद्य प्रतिपद्यां शुभतिथौ वासरः इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभराभाद्रा नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमविनय अवतीर्णस्य श्रीमहालक्ष्मी गोदासमेतस्य श्रीज्वालोग्रगण्डभैरण्ड योगानन्दलक्ष्मी नारसिंहस्वामिनः दिव्यपरिपूर्ण अनुग्रहेण विश्वशान्त्यर्थं लोककल्याणार्थं सर्वसम्पत्समृद्ध्यं च संकल्पिता नवाह्निक एककुण्डात्मका वार्षिक ब्रह्मोत्सव कर्मणः पूर्वाङ्गौ स्वस्तिवाचनपूर्वक रक्षाबन्धन महोत्सव कर्म करिष्यमाणः तदादौ द्रव्यशुद्ध्यर्थौ वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं करिष्ये एतत् कर्म श्रीपाञ्चरात्र शास्त्र दिव्यागमोक्त प्रकारेण सम्भावितनयनेन सम्भावितद्रव्येण यथा ज्ञानः करिष्यमाणानुग्रहात् करिष्यमाणः कुण्डमण्डपयागोपकरणादि समस्त द्रव्यशुद्ध्यर्थं च वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं च करिष्ये तदंग पात्रासादनं च करिष्ये ओम शन्नो देवेरभिष्टाय आपो भवन्तु पीतये श्री अर्घ्यरूपिण्ये नमः इत्यर्घ्यम् गङ्गायै पितृप्रियकरायै पाद्यरूपिण्ये नमः इति पाद्यम् ॐ सरस्वत्यै अमृतरूपिण्ये आचमनीयात्मन्ये नमः इत्याचमने ॐ वरुणाय स्नानीयात्मन्ये नमः इति स्नानीयम् ॐ शान्त्यै शुद्धोदकरूपिण्ये नमः इति शुद्धोदकम् परिकल्पयामि वैकुण्ठात् विरजानद्यै नमः आगच्छागच्छेति विरजानदीमावाह्या अष्टाक्षरिया सप्तवारमभिमन्त्रया अर्घ्यादिपात्रेषु किञ्चित् जलं निक्षिप्य शेषजलेन अस्त्रमन्त्रेण पूजापकरणानि प्रोक्षयेत् ॐ तुम्हो घल्टायै नमः ॐ धूम धूमोद्गिराय नमः धूमपात्र ॐ रं जगज्योतिरूपाय नमः सदीपं दीपपात्रं च भावाख्या धूपदीपै अभ्यर्चयेत् ॐ
धूपमाघ्रापयामि दीपं सन्दर्शयामि गजा